श्री बगलामुखी ब्रह्मास्त्रमाला स्तोत्रम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून्मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय। बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून् निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून् निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः श्री बगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीं। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः श्री बगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशसृणि दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून्मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः श्री बगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशसृणि दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून्मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः। मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रिणी दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु, शत्रूणां जिह्वां कीलय कीलय, बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय, सर्वाशां पूरय पूरय, शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय, जिह्वां कीलय, बुद्धिं विनाशय, शत्रून् मारय मारय, सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः, तस्य शत्रोः शययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः, सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः। मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रिणी दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु, शत्रूणां जिह्वां कीलय कीलय, बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय, सर्वाशां पूरय पूरय, शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय, जिह्वां कीलय, बुद्धिं विनाशय, शत्रून् मारय मारय, सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय। जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय, सर्वाशां पूरय पूरय, शत्रून् निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय, जिह्वां कीलय, बुद्धिं विनाशय, शत्रून् मारय मारय, सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः, तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः, सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु, शत्रूणां जिह्वां कीलय कीलय, बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय, सर्वाशां पूरय पूरय, शत्रून् निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय, जिह्वां कीलय, बुद्धिं विनाशय, शत्रून् मारय मारय, सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः, तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः, सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय, जिह्वां कीलय कीलय, बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मोकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशसृणि दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः श्री बगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशसृणि दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः क्षययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः। श्रीबगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः। मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः शययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः पङ्क्तिश्छन्दः श्री बगलामुखी देवता ह्रीं बीजं स्वाहा शक्तिः। मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रेणीदधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून् मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः। तस्य शत्रोः शययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। अस्य श्री बगलामुखी ब्रह्मास्त्रमाला मन्त्रस्य भगवान् महादेव ऋषिः, पङ्क्तिश्छन्दः, श्री बगलामुखी देवता, ह्रीं बीजं, स्वाहा शक्तिः, मम सर्वमनोरथसिद्ध्यर्थे पाठे विनियोगः। ध्यानं सौवर्णासनसंस्थितां त्रिनयनां पीतांशुकोल्लासिनीं हेमाभां रुचिराङ्गदं करयुगैः शङ्खं च चक्रं तथा हस्तैः पाशश्रिणी दधानममलं पीताम्बराढ्यां भजे। शत्रूणां स्तम्भकारिणीं विजयदां पीताम्बगलामुखीम्। ॐ ह्रीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय। ह्रीं ॐ स्वाहा। ॐ नमो भगवते शब्दाधिक्यं कुरु कुरु शत्रूणां जिह्वां कीलय कीलय बुद्धिं मूकं कुरु कुरु। ह्रीं ॐ स्वाहा। ॐ ह्रीं श्रीं बगलामुखी सर्वदुष्टानां मुखं स्तम्भय स्तम्भय जिह्वां कीलय कीलय बुद्धिं विनाशय विनाशय सर्वाशां पूरय पूरय शत्रून्निपातय निपातय। ॐ ह्रीं स्वाहा। ॐ ह्रीं बगलामुखी देवी शत्रूणां वाचं मुखं पदं स्तम्भय जिह्वां कीलय बुद्धिं विनाशय शत्रून्मारय मारय सर्वत्र विजयं कुरु कुरु। ॐ ह्रीं स्वाहा। इदं ब्रह्मास्त्रमालास्तोत्रं यः पठेत् प्रयतः शुचिः तस्य शत्रोः शययाति मृत्युरपि वशं भवेत्। वादविवादे जयं तस्य राजद्वारे च सम्पदः सर्वथा सुखी भवति। सत्यं सत्यं वदाम्यहम्। श्री बगलामुखी ब्रह्मास्त्रमाला स्तोत्रं बगलामुखी देव्यार्पणमस्तु।